మ శివాయ మహామృత్యుజయ స్తోత్రం రుద్రం పశుపతి స్థానం నీలకంఠ ముమాపతి నమామి శిరసా దంకిం నో మృత్యు కరిష్యతి నీలకంఠం కాళమూర్తిం కా कालनाशनं नमामि शिरसादेवम् किं नो मृत्युः करिष्यति नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसादेवम् किं नो मृत्युः करिष्यति वामदेवं महादेवं लोकनाथं जगद्गुरुम् नमामि शिरसा देवं किं नो मृत्युः करिष्यति देवदेवं जगन्नाथं देवेशं वृषभद्वजम् नमामि सिरसादेवं किं न मृत्युः करिष्यति त्र्यक्षम् चतुर्भुजं शान्तं जटामकुतधारिणम् नमामि शिरसादेवम् किं न मृत्युः करिष्यति भस्मोद्धूलितसर्वाङ्गम् नागाभरणभूषितं नमामि शिरसादेवम् किं नो मृत्यु करिष्यति शान्तम् अक्षमालाधरं हरं नमामि सिरसादेवं किं नो मृत्युः करिष्यति आनन्दं परमं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति अर्धनारीश्वरं देवम् पार्वती प्राणनायकम् नमामि शिरसा देवं किं नो मृत्युः करिष्यति प्रलयस्थितिकर्तार प्रलयस्थितिकर्तारमादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति व्योमकेशं विरूपाक्षं चन्द्रार्थकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति गङ्गाधरं शशिधरम् शङ्करं शूलपाणिनम् गंगाधरं महादेवं सर्वाभरणभूषितं नमामि देवं किं नो मृत्युः करिष्यति अनातः परमानन्तं कैवल्यपदगामिनी नमामि देवं किम् मृत्युः करिष्यति स्वर्गापवर्गदातारम् सृष्टिस्थित्यन्तकारणम् नमामि शिरसा देवं किं नो मृत्युः करिष्यति कल्पायुर्देहि मे पुण्यम् यावदायुररोगताम् नमामि देवं किं नो मृत्युः करिष्यति शिवेसानां महादेवं वामदेवं सदाशिवम् नमामि देवं किं नो मृत्युः करिष्यति उत्पत्तिस्थितिसंहार कर्तारमीश्वरम् गुरुम् नमामि शिरसा देवम् किम् न मृत्युः करिष्यति फलश्रुति मार्कण्डेयकृतं स्तोत्रं यः पतेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति नाग्निचौरभयम् क्वचित् सतावर्त प्रकत्व्यम संकटे कष्टनाशनम सुचिर्भूत्वा पते स्तोत्रम सर्वसिद्धिप्रदायकम मृत्युंजय महादेव त्राहि माम शरणागतम जन्म मृत्यु जरा पीडितं कर्म बन्धनैः तावकस्त्वगतः प्राणस्वच्छितोऽहम् सदा मृड इति विज्ञाप्य देवेशं त्र्यम्बकाक्यमनुम् जपेत् नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनासाय नियोगिना पतये नम नम शिवाय सांबाया हर ये परमात्म प्रणत क्लेनाशा योगिना पतए नम ओं नम शिवाय ओम श्री नीलकंठाय स्वस्ति